अथ श्रीमद्भागवत महात्म्यम् अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरया जुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनामभिवाद्य महामतिं कथामृतरसास्वादकुशलः शौनको ब्रवीत्। शौनको उवाच अज्ञानध्वांत विध्वंस कोटि सूर्य समप्रभा सूताख्या हि कथासारं मम कर्णरसायनं। भक्ति ज्ञान विरागाप्तो विवेको वर्धते महान् माया मोह निरासश्च वैष्णवैक्रियते कथं। ये घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणं। श्रेयसां यद् भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं सत्स्वत्साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुहृद्रुः स्वर्गसम्पदं प्रयच्छति गृहप्रीतो वैकुण्ठं योगी दुर्लभं। सूत उवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं। भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रासत्रासनिर्णासहेतवे श्रीमद्भागवतं शास्त्रं कलौ कीरेण भाषितम्। एतस्मादपरं किञ्चिन् मनः शुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवाः सत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वकार्य कुशलाः सुराः कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधा राज्ञा प्रपीयतां प्रभाष्यामो वयं सर्वे श्रीमद्भागवतामृतं। क्व सुधा क्व कथा लोके क्व काचः क्व मणिर्महान् ब्रह्मरातो विचार्येवं तदा देवा जहासः अभक्तास्तांश्च विज्ञाय न ददौ कथामृतं। श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुरा धाता विविस्मितः सत्यलोके तुलां बध्वा तोलयत्साधनान्यजः लघून्यन्यानि जातानि गौरवेणेदं महत्। तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनीरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकं। सप्ताहेन श्रुतं चेतत् सर्वथा मुक्तिदायकं सनकाद्यै पुरा प्रोक्तं नारदाय दयापरै। यद्यपि ब्रह्मसम्बन्धाच्युतमेतत् सुदर्शिना सप्ताहश्रवणविधिः कुमारैस्तस्य भाषितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च विधिस्रवे कुतः प्रीतिसंयोगः कुत्र तैषः। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत् प्रोक्तं रहस्यं विचार्य च। एकदा हि विशालायां चत्वार ऋषयो मलाः सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदं। कुमाराऊचुः कथं ब्रह्मणदीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणं। नारद उवाच अहं तु पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुत्रचिच्चर्म मनः सन्तोषकारकं। कलिनाधर्ममित्रेण धरेयं बाधिताधुना सत्यं नास्ति तपः शौचं दया दानं न विद्यते। उदरं भरिणो जीवा वराकः कूटभाषिणः मन्दाः सुमन्दमतयो मन्दभाग्यायुपद्रुताः पाखण्डनिरताः सन्तो विरक्ताः सपरिग्रहा। तरुणी प्रभुता गीः शालको बुद्धिदायकः कन्या विक्रयणो लोभात् दम्पतीनां च कलकनम्। आश्रमा यवनैरुद्धासीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः। न योगी नैव सिद्धो वा न ज्ञानी सक्रियो नरः कलिदावादलेनाद्य साधनं भस्मतां गतम्। अट्टशूला जनपदाः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह। एवं पश्यन् कलेर्दोषान् पर्यटन्नवनीमहं यामुनं तटमापन्नो यत्र लीला हरेरभूत्। तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः। एका तु तरुणी तत्र निषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तानचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयोः पुरः। दशदिक्षु निरीक्षन्ति निरक्षितारं निजं वपुः वीज्यमाना सतस्त्रिर्भिर्बोध्यमाना मुहुर्मुहुः। दृष्ट्वा दूरात् गतः सोऽहं कौतुकेन तदन्तिकम्। मां दृष्ट्वा चोथिता बाला विह्वला चाब्रवीद्वचः। बालोवाच भो साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा। नारद उवाच काशी त्वं का विमौचे मा नार्यः का पद्मलोचनाः वद देवि सविस्तारं स्वस्य दुःखस्य कारणं। बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मतौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्या
सर्तश्चीमामत्सेवार्थं समागताः तथापि न च मे श्रेयः सैवितायासुरैरपि इदानीं शृणु मद्वार्ता सञ्चित्तस्त्वं तपोधन वार्ता मे वितताप्यस्ति तां श्रुत्वा सुकुमावः उत्पन्ना द्रविडेशाहं वृद्धिं कर्णाटके गता क्वचित् महाराष्ट्रे जुगूर्जरे जीर्णतां गता तत्र घोरकलेर्योगात् पाखण्डै खण्डिताङ्गका दुर्बलाहं चिरं याता पुत्राभ्यां सह मन्दताम् वृंदावनं पुनः प्राप्य नवीनेन स्वरूपिणी जाताहं युवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतौ मे क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जलठत्वं सुमायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतौ विरुद्धा विमौ कुतः त्रयाणां सह चारित्वा द्वयपरीत्यं कुतः स्थितं घटते जलठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाभिष्टमानसा वद योगनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे न विषादस्त्वया कार्यो हरिसङ्क्ते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमोचे मुनीश्वरः नारद उवाच शृणुष्वावहिता बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जनाघासुरायन्ते साठ्यदुष्कर्मकारिणः इह सन्तो विषीदन्ति प्रहृष्यन्ति यसाधवः दत्ते धैर्यं तु यो धीमान् स धीरः पण्डितोऽथवा अस्पृशानवलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमज्जाता मङ्गलं नापि दृश्यते न त्वामपि सुखैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नवा धन्यं वृन्दावनं तेन भक्तिं नृत्यति यत्र च अत्रयमौग्राहका भावान्न जलामपि मुञ्चतः किञ्चिदात्मसुखेनेह प्रसुप्तिर्मनयते नयु भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो यशुचिः कलिः प्रवृते तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हृणाप्यधर्मै कथमीक्षति इमं मे संशयं चिन्त्वी तद्वाचा सुखितास्म्यहम् नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कसमलं ते गमिष्यति यदा मुकुन्दो भगवान् क्षमां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजयैराज्ञादीनवत्सरणं गतः न मया मारणीयोऽयं सारङ्गः इव सारभूक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलमलभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातः स्थापितवान् कलिज्जानां सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतोऽधुना पद्धार्था संस्थिता भूमौ बीजहीना स्पृहा यथा विप्रैर्भागवती वार्ता गेहे गेहि जने जने कारिताकणलोभेन कथा सारस्ततो गतः अत्युग्रभूरि कर्माणो नास्तिकारौर्वा जनाः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थतार सारस्ततो गतः महाकामक्रोध महालोभस्तृष्णा व्याकुलचेतसः तेऽपि तिष्ठति तपसि तपः सारस्ततो गतः मनसच्चाजया लोभात् दम्भात् पाखण्डसंश्रयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतं पण्डिताश्वगलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्ष्या मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदायपुरःसरा एवं प्रलयतां प्राप्तो वस्तुसारः स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूय श्रूयतां तच्च सौनक भक्तिरुवाच सुरर्षे त्वं हि धन्योऽसि मदभाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायाधवस्ति वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये भक्तिनारद समागमो नाम प्रथमोपायन कृष्ण